श्रीगणेशाय नमः विनियोगः ॐ अस्य श्रीशिवरक्षास्तोत्रमन्त्रस्य याज्ञवल्क्यऋषिः श्रीसदाशिवो देवता अनुष्टुच्छन्दः श्रीसदाशिवप्रीत्यर्थं शिवरक्षास्तोत्रजपे श्री विनियोगः ॐ श्रीशिवरक्षास्तोत्रम् श्री श्री चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दश भुजम् शिवरक्षां नरः गङ्गाधर शिरप्पातु। पातु नयने मदनध्वंसी कर्णौ सर्पविभूषणः घ्राणं पातु पुरारार्ती मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां क्षितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जय पातु कटिव्याघ्रजिनाम्बरः सक्थिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वर पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता उल्फौ पातु गनादिपः चरणौ करुणा सिन्धुः सर्वाङ्गानि सदा शिवः एतां शिवबलोपेतां रक्षाम्यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाचाद्या श्रैलोक्ये विचरन्ति ये दुरादाशूपलायन्ते शिवनामापि रक्षणात् अभयङ्करनामेदं कवचं पार्वतीपते भक्त्यां बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् रुद्धाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दश भुजं शिवरक्षां पठेन्नरः गङ्गाधरशिरः पातु भालमर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणः घ्राणं पातु पुरारार्ती मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां क्षितिकन्धरः श्रीकण्ठः पातु मे कण्ठम् स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिमृत्युञ्जय पातु कटिव्याघ्रजिनाम्बरः सक्थिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वर पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणादिपः चरणौ करुणासिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षाम्यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् गृहभूतपिशाच्चाद्या श्रैलोक्ये विचरन्ति ये दुरादाशूपलायन्ते शिवनामापि रक्षणात् अभयङ्करनामेदं कवचं पार्वतीपते भक्त्याम् विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरी विनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजम् शिवरक्षाम् शिवरक्षां पठेन्नरः गङ्गाधर शिरः पातु भालमर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्प विभूषणः घ्राणं पातु पुरारार्ती मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां क्षितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिमृत्युञ्जयः पातु कटिव्याघ्रजिनाम्बरः सक्तिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वर पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणादिपः चरणौ करुणासिन्धुः सिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षाम्यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाच्चाद्या श्रैलोक्ये विचरन्ति ये दुरादाशूपलायन्ते शिवनामापि रक्षणात् अभयङ्करनामेदं कवचं पार्वतीपते भक्त्याम् विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरी विनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकम् शिवं ध्यात्वा दशभुजम् शिवरक्षाम् शिवरक्षां पठेन्नरः गङ्गाधर शिरः पातु भालमर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्प विभूषणः पातु पुरारार्ती मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां क्षितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिमृत्युञ्जयः पातु कटिव्याघ्रजिनाम्बरः सक्तिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वर पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणादिपः चरणौ करुणा सिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षाम्यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाच्चाद्या श्रैलोक्ये विचरन्ति ये दुरादाशूपलायन्ते शिवनामापि रक्षणात् अभयङ्करणामेदं कवचं पार्वतीपते भक्त्याम् बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजम् शिवरक्षाम् शिवरक्षां पठेन्नरः गङ्गाधर शिरः पातु भालमर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणः घ्राणं पातु पुरारार्ती मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां क्षितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिमृत्युञ्जयः पातु कटिव्याघ्रजिनाम्बरः सक्तिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वर पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणादिपः चरणौ करुणासिन्धुः सिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षाम्यः सुकृति पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् गृहभूतपिशाच्चाद्या श्रैलोक्ये विचरन्ति ये दुरादाशूपलायन्ते शिवनामापि रक्षणात् अभयङ्करनामेदं कवचं पार्वतीपते भक्त्याम् बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजम् शिवरक्षां पठेन्नरः गङ्गाधर शिरः पातु भालमर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणः घ्राणं पातु पुरारार्ती मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां क्षितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् ृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिं मृत्युञ्जयः पातु कटिव्याघ्रजिनाम्बरः सक्थिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वर पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणादिपः चरणौ करुणा सर्वाङ्गानि सदा शिवः एतां शिवबलोपेतां रक्षाम्यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाच्चाद्या श्रैलोक्ये विचरन्ति ये दुरादाशू शिवनामापि रक्षणात् अभयङ्करनामेदं कवचं पार्वतीपते भक्त्यां बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनं गौरीविनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजं शिवरक्षां पठेन्नरः गङ्गाधर शिरः पातु भालमर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणः घ्राणं पातु पुरारार्ती मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां क्षितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिमृत्युञ्जयः पातु कटिव्याघ्रजिनाम्बरः सक्तिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वर पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणादिपः चरणौ करुणा सिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षाम्यः सुकृति पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाच्चाद्या श्रैलोक्ये विचरन्ति ये दुरादाशूपलायन्ते शिवनामापि रक्षणात् अभयङ्करनामेदं कवचं पार्वतीपते भक्त्याम् विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरी विनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजम् शिवरक्षां पठेन्नरः गङ्गाधर शिरः पातु भालमर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणः घ्राणं पातु पुरारार्ती मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां क्षितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिमृत्युञ्जय पातु कटिव्याघ्रजिनाम्बरः सखिनी पातु दीनार्त शरणागतवत्सलः उरु महेश्वर पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणादिपः चरणौ करुणा सिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षाम्यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाच्चाद्या श्रैलोक्ये विचरन्ति ये दुरादाशूपलायन्ते शिवनामापि रक्षणात् अभयङ्करणामेदं कवचं पार्वतीपते भक्त्याम् विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षाम् यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरी विनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजम् भुजम् शिवरक्षां पठेन्नरः गङ्गाधर शिरः पातु भालमर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणः घ्राणं पातु पुरारार्ती मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां क्षितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिमृत्युञ्जयः पातु कटिव्याघ्रजिनाम्बरः सक्थिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वर पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणादिपः चरणौ करुणासिन्धुः सिन्धुः सदाशिवः एतां शिवबलोपेतां रक्षाम्यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाच्चाद्या श्रैलोक्ये विचरन्ति ये दुरादाशूपलायन्ते शिवनामापि रक्षणात् अभयङ्करनामेदं कवचं पार्वतीपते भक्त्यां बिभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरी विनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दशभुजम् शिवरक्षाम् शिवरक्षां पठेन्नरः गङ्गाधर शिरः पातु भालमर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्पविभूषणः घ्राणं पातु पुरारार्ती मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां शितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिमृत्युञ्जयः पातु कटिव्याघ्रजिनाम्बरः सक्थिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वर पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणादिपः चरणौ करुणासिन्धुः सिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षाम्यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाच्चाद्या श्रैलोक्ये विचरन्ति ये दुरादाशु पलायन्ते शिवनामापि रक्षणात् अभयङ्करनामेदं कवचं पार्वतीपते भक्त्याम् विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुत्थाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत् चरितं देवदेवस्य महादेवस्य पावनम् अपारं परमोदारं चतुर्वर्गस्य साधनम् गौरी विनायकोपेतं पञ्चवक्त्रं त्रिनेत्रकं शिवं ध्यात्वा दश शिवरक्षां पठे नरः गङ्गाधर शिरः पातु भालमर्धेन्दुशेखरः नयने मदनध्वंसी कर्णौ सर्प घ्राणं पातु पुरारार्ती मुखं पातु जगत्पतिः जिह्वां वागीश्वरः पातु कन्धरां क्षितिकन्धरः श्रीकण्ठः पातु मे कण्ठं स्कन्धौ विश्वधुरन्धरः भुजौ भूभारसंहर्ता करौ पातु पिनाकदृक् हृदयं शङ्करः पातु जठरं गिरिजापतिः नाभिमृत्युञ्जयः पातु कटिव्याघ्रजिनाम्बरः सक्तिनी पातु दीनार्त शरणागतवत्सलः उरुमहेश्वर पातु जानुनी जगदीश्वरः जङ्घे पातु जगत्कर्ता गुल्फौ पातु गणादिपः चरणौ करुणासिन्धुः सिन्धुः सर्वाङ्गानि सदाशिवः एतां शिवबलोपेतां रक्षाम्यः सुकृती पठेत् स भुक्त्वा सकलान् कामान् शिवसायुज्यमाप्नुयात् ग्रहभूतपिशाच्चाद्या श्रैलोक्ये विचरन्ति ये दुरादाशूपलायन्ते शिवनामापि रक्षणात् अभयङ्करनामेदं कवचं पार्वतीपते भक्त्याम् विभर्ति यः कण्ठे तस्य वश्यं जगत्त्रयम् इमां नारायणः स्वप्ने शिवरक्षां यथा दिशत् प्रातरुद्धाय योगीन्द्रो याज्ञवल्क्यस्तथा लिखत् इति श्रीयाज्ञवल्क्य प्रोक्तं शिवरक्षास्तोत्रं सम्पूर्णम्